ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರ ಗುರು ಸಾಕ್ಷಾತ್ ಪರಂ ಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. ಓಂ ಓಂ ನಾರಾಯಣ ನಾರಾಯಣ ನಾರಾಯಣ. ಅನಂತರಂ ದ್ವಿತೀಯ ಮಂತ್ರೋ ಜಾತಃ. ಬಹುದಿನೇಭ್ಯಃ ದ್ವಿತೀಯ ಮಂತ್ರೋ ಜಾತಃ. ಅದನ್ನು ತೃತೀಯ ಮಂತ್ರಂ ಆರಂಭ. ಚರ್ಚಾಪಿ ಸಮಾಪ್ತ ಅನೇನ. ಚರ್ಚಾ का प्रजापतेः ज्ञानं कथमभूत्. एकत्व तत्र चर्चा याः नाम अस्ति प्रजापतेः कथम् एकत्वदर्शनलाभः. ಒಂದು ನಿಮಿಷಪ್ಪ, ನಾನಿದು ಒಂದು ಸೆಕೆಂಡ್ ಇದಿಟ್ಟರೆ ಇನ್ನು ಬೆಟರ್ ಆಗ್ತದೆ ನನ್ನ ರೆಕಾರ್ಡಿಂಗ್. अधुना स्पष्टं श्रूयते. अतः प्रजापतेः कथम् एकत्वदर्शनलाभः. आक्षेपः एकत्वदर्शनं व्यर्थम् इत्यादिकं. तस्य समाधानं प्रजापतेः उपदेशमन्तरेण ज्ञानप्राप्तिः. तत्पश्य. अत एव आनन्दगिरी अस्य वाक्यस्य विरुद्धमेव ब्रूते. अतएव नांगीक्रियते. अस्तु, अनन्तरं निश्चयो अभूत्. प्रजापतेः ज्ञानं तथा भवति. उपदेशं विनैव ज्ञानं भवति. तत्र उपदेशं विना ज्ञानं भवति कस्यचिदेव प्रजापतिसदृशस्य, न तु सर्वेषां. किन्तु अन्ये यथाधिकारं अन्यसाधनानि अपेक्षन्ते. कस्यचित् श्रद्धा अपेक्षिता, कस्यचित् गुरुसेवा अपेक्षिता, कस्यचित् तपः, कस्यचित् कर्मयोगः, कस्यचित् सन्यासः इत्यादिकं विविधसाधनानि तत्तत् अधिकारिणा अपेक्षन्ते. प्रजापतेः विशिष्टत्वात् ज्ञानं किं तत् वैराग्यं, विशेषज्ञानं, विशेषवैराग्यं, विशेष ऐश्वर्यम्, एतत् सर्वं चतुष्टयं सह सिद्धमस्तीति सः एतत् सर्वम् नापेक्षते. एतत् सर्वमित्युक्ते द्विविधानि साधनानि, सहकारी साधनानि, मुख्यसाधनञ्च. सहकारी साधनानि शमदमादिगुणाः, मुख्यसाधनं च श्रवणमरणनिदिध्यासनं. सः गुरुमुखात् श्रवणमपि नापेक्षते, सहकारी साधनान्यपि नापेक्षते. सहकारी साधनैर्विना शमादिगुणाः तस्य सहसिद्धा भवन्ति. श्रवणमपि अनपेक्षितं स्वयमेव विचारेण आत्मानम् अवगच्छति इति तात्पर्यम्. अस्तु, अनन्तरं पश्यामः. सवै नैवरे मे मंत्रं पश्य. तृतीय मंत्रं पश्य. सवै नैवरे मे. सः स प्रजापतिः आदौ अभिभेत्, अनन्तरं विवेकेन भयम् अपागच्छत्. तदनन्तरं सवै नैवरे मे. नैवरे मे इत्युक्ते प्रजापतिः एकाकित्वात् नैवरे मे. अन्वये अस्ति पश्य. एकाकित्वात् सवै नैवरे मे. नैवरे मे इत्युक्ते अरं न रमत. सुखं रतिं नान्वभूत्. तस्माद् एकाकी न रमते. सर्वोऽपि जनः यदा एकाकी भवति सोऽपि नैव रमते. अस्तु, अनन्तरं तर्हि यदा रतिर्नासीत्, रति इत्युक्ते सुखानुभवं, तस्य प्रजापतेः यदा सुखानुभवं नासीत्, स सुखानुभवाय किमकार्षित्? स्वद्वितीयमैच्छत्. अतः सः आत्मनः द्वितीयमैच्छत्. आत्मनः द्वितीयसम्बन्धेनैव सुखं जायते इति. ಇದು ವಿಚಿತ್ರ ಇದೆ ನೋಡಿ. पूर्वं एकाकित्वात् भीतवान् अल्लवे. एकाकित्वात् अल्ल, द्वितीयं चिन्तयित्वा भीतवान्.
पूर्वस्मिन् मन्त्रे द्वितीयादेव भयं भवति खलु, द्वितीयादेव भयं भवति, द्वितीयं नास्ति इति सुखमन्वभूत्। यदा आत्मनो द्वितीयं नास्ति इति अवागच्छत्, आत्मनो द्वितीयस्य अभावं ज्ञात्वा सुखमन्वभूत्, सुखं प्राप्तवान्। अधुना द्वितीयं नास्ति इति दुःखम् अनुभवति, सुखार्थं द्वितीयम् इच्छति। परस्परविरुद्धमस्ति न वा? पूर्वं द्वितीयम् अस्ति इति मत्वा दुःखम् अन्वभूत्, द्वितीयं नास्ति इति सुखम् अन्वभूत्। द्वितीयं नास्ति इति विज्ञाय सुखेन अतिष्ठत्। अधुना अय्यो द्वितीयं नास्ति इति दुःखम् अनुभवामि, द्वितीयमेव इच्छामि सुखार्थम् इति। अत एव पूर्वमन्त्र अस्य समन्वयः न शक्यते केनचित् कर्तुं। हलो, अस्य समन्वयः न शक्यते केनचित् कर्तुं। शङ्कराचार्येण वा सुरेश्वराचार्येण वा आनन्दगिरिणा वा सच्चिदानन्देन्द्रस्वामिभिर्वा न केनचित् समन्वयः कर्तुं शक्यते। कुत इति चेत् तत् कथा समन्वयार्थं नोपदिष्टमत्र। हलो, समन्वयार्थम् अत्र विषयाः नोपदिष्टाः। कथाप्रसङ्गे कथायां विविधप्रसङ्गाः ये सन्ति, प्रसङ्गयोः परस्परविरोधः अस्त्येव, किन्तु तस्य तात्पर्यम् अन्यत्। एकैकस्य तात्पर्यं पृथक् ग्रहणीयं, तावदेव। अत्र एकैकवाक्यस्य विस्तरेण चर्चा न कर्तव्या, स्वतन्त्रतया। एकैकप्रसङ्गः पृथक् विचार्यते चेत् विरोधो भवति। पुनः तयोः समन्वयार्थं क्रियते चेत् विरोधो भवति। अत्र मुख्यतात्पर्यं तु यथा मयोक्तं, प्रथमषड्मन्त्रेषु षण्मन्त्राणां तात्पर्यं, षण्मन्त्राणां किमुच्यते, समग्रतात्पर्यं, सर्वेषां समग्रतात्पर्यं पश्य तथैव अवगम्यते। एकैकमन्त्रस्य वा परस्परसम्बन्धेन वा अवगन्तुं न शक्यते इति आदौ अवगन्तव्यम्। अत एव अनावश्यक समन्वयाय प्रयतिते सति एवं विरोधः तिष्ठति। विरोधस्य परिहाराय कृतप्रयत्नः इतोपि नूतनं विरोधम् आनयति। एवमेव अभूत् किल। अस्य प्रथममन्त्रे एव विरोधः आसीत्। अन्यन्नास्ति, यदा अन्यन्नास्ति, यदा एकः एव आसीत्, किमर्थं भीतवान्? अन्यः नासीदेव, अहो अहम् एकाकी अस्मि इति एकाकी स्थित्वा भयं किमर्थं? पुनः भयनिवारणं, भयनिवृत्तिः कथमभूत्? पुनः एकाकित्वज्ञानेनैव भयनिवृत्तिरभूत्। एतत् सर्वं विस्तरेण न विचारितव्यं। कुत इति चेत् तस्य तात्पर्यम् अन्यदेव, तस्य तात्पर्यम् अन्यदेव। तत्र एकाकी अस्ति तावदेव, स्वयं एकाकी अस्ति। अत एव एतत् एकाकी अस्ति, द्वितीयम् ऐच्छत् तावदेव। अत्र सर्वसृष्टिरूपः स्वयमेव। तैत्तरीयम् अवगच्छसि? तैत्तरीयमन्त्रस्य साहाय्यं क्रियते, साहाय्यं गृह्यते चेत् अस्य समन्वयः कर्तुं शक्यते। तैत्तरीयमन्त्रे सत्यं ज्ञानमनन्तं ब्रह्म इति उक्त्वा, सत्यं ज्ञानमनन्तं ब्रह्म इति ब्रह्मस्वरूपम् उक्त्वा, तत्र भाष्यकारः सत्यस्वरूपं विस्तरेण वर्णयति, प्रतिपादयति। अनन्तरं ज्ञानं किं, ज्ञानशब्दस्य अर्थः चिन्मात्रमेव इति विस्तरेण प्रतिपाद्य यदा अनन्तशब्दः आयाति, अनन्तशब्दस्य प्रतिपादनाय अनन्तरं मन्त्रः उच्यते। कस्सः आत्मा, अदेनप्प सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सह ब्रह्मणा विपश्चितेति तस्माद्वा, अत्र पश्य, तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः। नौ ततः सृष्टिः किमर्था?
यदि आनन्दस्वरूपः एव सः आत्मा आनन्दस्वरूपः एव सृष्टि किमर्थ आनन्दस्वरूपः सृष्टिं नेच्छति सृष्टिं किमर्थम् इच्छति आनन्दस्वरूपः सृष्टि आनन्दस्वरूपस्य परिपूर्णस्य सृष्टिरनपेक्षिता सृष्टि किमर्थं भोगार्थमेव कर्मार्थं भोगार्थमेव सृष्टि इत्युक्ते नानापदार्थाः इत्युक्ते तत्र साधनानि सन्ति साध्यं च अस्ति साधनं साध्यं साधकः आत्म कर्तारः साधकाः भवन्ति करणानि च साधनानि भवन्ति कर्मार्थं कर्मफलं च साध्यं भवति भोगार्थं हलो एवमेव खलु तर्हि सृष्टि किमर्थं यदा कर्ता आत्मानं दुःखिनं मन्यते सुखमपेक्षते सः करणैः कर्माण्याचर्य भोगान् प्राप्नोति किन्तु तत्र तैत्तरीयमन्त्रे भोगार्थं सृष्टिर्नोक्ता तत्र भाष्यकाराणां व्याख्यानम् अत्युत्तमः तत्र अस्ति तदेव मनसि कृत्वा सर्वत्र अवगन्तव्यं सर्वत्र सृष्टेः तात्पर्यं यथा तैत्तरीय उपनिषत्सु उक्तम् अन्यत्र नोक्तम् अन्यत्र इत्युक्ते अन्यत्रापि क्वचिदस्ति मुण्डके अस्ति तत्र अस्ति सूत्रभाष्येपि स्पष्टतया उक्तं सृष्टेः तात्पर्यं जगत् सर्वमपि परमात्मैव जगतः सर्वस्य परमात्मना एकत्वज्ञानायैव सृष्टिरुपदिष्टा तत्र अनन्तशब्दस्य विवरणाय कथं परमात्मा अनन्तो भवति इति अनन्तशब्दस्य विवरणाय सृष्टिरुच्यते भाष्यकारेण तत्र उक्तं तस्माद्वा एतस्माद् आत्मना आकाशः सम्भूतः आकाशादिसृष्टिः किमर्थमुपदिश्यते अत्र यद्यत् सर्वमपि जगतु परमात्मनः एव जातत्वात् परमात्मनः अनन्तत्वं ज्ञायते अनन्तत्वम् इत्युक्ते आनन्दत्वं स्वयम् आनन्दी इति उक्तं खलु यो वेदनिहितं गुहायां परमे व्योमन् यो वेदनिहितं गुहायां किमुच्यते सुखं किं तत् सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् सोष्णुते सर्वान् कामान् सः सर्वान् कामान् सः स अश्नुते इत्युक्ते सर्वकामभिः सह सर्वकामानि युगपदेव अश्नुते इत्युक्ते आनन्दी भवति इत्येव तात्पर्यं पूर्णानन्दो भवति इत्येव तात्पर्यं यदा पूर्णानन्दः अभूत् किमर्थं पुनः सृष्टिः यदा पूर्णानन्दी पूर्ण आनन्दस्वरूपः एव अस्मि इति यदा अवगच्छते किमर्थं सृष्टिः पूर्णानन्दमित्युक्ते सः अनन्तः अनन्तत्वेनैव पूर्णानन्दो भवति तस्य अनन्तत्वं कीदृशम् इति पूर्णानन्दः कीदृशः पूर्णानन्दः इत्युक्ते सर्वे काम्यपदार्थाः कामाः कामभोगाः सर्वे अपि आत्मन्येव अन्तर्भवन्ति सर्वविविधकामैः विविधकामानाम् उपभोगेन यो आनन्दलेशः जायते ते सर्वेपि आनन्दाः आत्मन्येव अन्तर्भवन्ति आत्मनः एव आनन्दस्वरूपत्वात् सर्वे लौकिकानन्दाः आत्मन्येव अन्तर्भवन्ति प्रापञ्चिक आनन्दाः आत्मन्येव अन्तर्भवन्ति अत एव आत्मा आनन्दस्वरूपः इति प्रतिपादनाय सृष्टिरुच्यते स आनन्दः एव अनन्तशब्देन उच्यते अनन्तः एव आनन्दो भवति अनन्त इत्युक्ते सर्वोऽपि प्रपञ्चः स्वयमेव सर्वेपि भोगाः आत्मन्येव सन्ति स्वयं परिपूर्ण आनन्दस्वरूपः भवति इति तत्र आनन्दस्वरूपस्य प्रतिपादनाय सृष्टिरानीता यथा तैत्तरीये एवं प्रतिपादितं स विषयः अत्र आनेतव्यः अनन्तरमत्र नैवरेमे सृष्टिः सो कामयता बहुस्यां प्रजा येति इत्यपि उक्तं तत्र सो अकामयत किमर्थम् अकामयत स किमर्थम् इच्छति
ऐच्छत् सृष्टिं किमर्थम् ऐच्छत् सृष्टेरिच्छा तत्र तत्र किमपि लोपः किमपि लोपः अस्ति इति किमपि लोपः उच्यते न्यूनता आत्मनि न्यूनता अस्ति इति दुःखम् अस्ति इति ಅಂದರೆ सुखलोपः अल्लवे सुखलोपः अस्ति इति तत् लोपस्य परिपूरणाय सुखप्राप्तये सृष्टिरिति नोक्तं तत्र तत्र सो कामयत इत्युक्ते स चैतन्यस्वरूपत्वात् अकामयत सर्वं स्वयमेव इति प्रतिपादनाय तत्रोक्तम् अत्रापि सृष्टेः तात्पर्यं सर्वं सृष्टिस्वरूपम् ईश्वर एव अत्र सृष्टेः ईश्वरस्य सृष्टिरूपत्वम् अत्र प्रजापतिरुच्यते विराड् रूपः समष्टिजगद्रूपः स्वयं जगद्रूपेण अवतीर्णः स्वयं नानाजगद्रूपेण अखण्डजगद्रूपेण विश्वरूपेण अवतीर्णः इति प्रजापतिम् अथवा विराट् रूपं वैराजं विश्वरूपत्वेन प्रतिपादयति तेन विश्वरूप उपासनं कृत्वा वयमपि विश्वरूपस्थानं प्राप्नुमः तावदेव विश्वरूपस्य कथं सुखं भवति स्वयं विश्वरूपत्वादेव सुखी अस्ति अस्मिन्नेव मुख्यतात्पर्यम् अस्ति किन्तु तर्हि भाष्यकारैः एतत् सर्वं किमर्थं व्याख्यातं न जाने ते सर्वेपि भाष्यकारैः एतत् विषयान्तरगमनमेव अप्रासङ्गिकविषयमेव प्रसङ्गात् अन्यत्र गमनमेव प्रसङ्गं परित्यज्य अप्रसङ्गविषयेषु एवं चर्चा भवति अयं विषयः केनचित् न विचारितः भाष्यकारेण वा सुरेश्वरेण वा आनन्दगिरिणा वा श्रीचरणेन वा सच्चिदानन्दस्वामिभिः वा एतत् सर्वं न विचारितम् अयं ममाभिप्रायः अत्र उच्यते किन्तु किमर्थं भाष्यकारैरेवं कृतम् अत्र किमपि मम अयम् अभिप्रायः भाष्यकारात् पूर्वं भर्तृप्रपञ्चस्य व्याख्यानमासीत् तस्य व्याख्यानमेवमासीत् तस्य व्याख्यानं गृहीत्वा किञ्चित् परिवर्त्य किञ्चित् तत्र दोषान् परिमार्ज्य तदेव व्याख्यानक्रमः अनुसृतः अत एव एवम् अभूत् ಒಬ್ಬರು ನಮ್ಮ ಉಪನಿಷತ್ತು ಭಗವದ್ಗೀತಾ ಆಧುನಿಕಾः ಅಥವಾ ವೈದೇಶಿಕ ಇಂಡಾಲಜಿಸ್ಟ್ ಜನಾः किमपि अन्यथा व्याचक्षते व्याख्यानं कुर्वन्ति तस्य परिमार्जनं कुर्वन् अस्माभिरपि स एव विषयः ग्रहीतव्यः तमेव विषयं गृहीत्वा अस्माभिरपि विचारः कर्तव्यः अल्लवे यथा येषु दिनेषु तदेव दृश्यते हू फौण्डेड् द रिलीजन् हू फौण्डेड् हिन्दुइजम् स प्रश्नः अस्मत् शास्त्रेषु कुत्रापि नास्ति कुतः इत्युक्ते वैदेशिकमतानां मतेषु तस्य संस्थापकः कश्चन भवति तद् गृहीत्वा अत्र पश्यन्ति हिन्दुमतस्य संस्थापकः कः अल्लवे देन् तस्य एको ग्रन्थः कः भगवान् सृजति सो हिन्दुमतस्य भगवान् कः कीदृशो भवति हिन्दुमतस्य भगवान् कीदृशो भवति स किमर्थं जगत् सृजति सः किमपि एकं प्राफिट् विशेषं प्रवादिनम् अवचित्य प्रवादिनं गृहीत्वा तन्मूलकं जगते उपदेशं प्रेषयति सो इति यथा इस्लां क्रिस्तु मतयोः अस्ति तमेव प्रमाणं गृहीत्वा प्रमाणमित्युक्ते आदर्शं तदेव स्टाण्डर्ड् इत्युक्ते प्रकारः प्रामाणिकप्रकारं गृहीत्वा हिन्दूमतमपि तेन प्रकारेणैव व्याख्यातुम् इच्छन्ति हलो
ಅದೇ ಆಗುತ್ತದೆ. ಅದರಿಂದ ಇಫ್ ಎನಿಬಡಿ ವಾಂಟ್ಸ್ ಟು ಇಫ್ ಯದಿ ಕಶ್ಚನ ಹಿಂದೂ ಮತಂ ಪ್ರತಿಪಾದಯಿತುಮಿಚ್ಛತಿ ತಥೈವ ಪ್ರತಿಪಾದನೀಯಂ ಕುತ ಇತಿ ಚೇತ್ ಸರ್ವೇಪಿ ತಾದೃಶ ಪ್ರಶ್ನಾನೇವ ಕುರ್ವಂತಿ. अस्मत् बालाः बेङ्गलूरुनगरे, अधुना बेङ्गलूरुनगरे अस्मि, बेङ्गलूरुनगरे कदाचित् इतः पूर्वं यदा दट् गिरिनगरे आसं कञ्चित् कालमहं, तदा तत्र ब्राह्मणबालकानां किमुच्यते ग्रीष्मकाले ब्राह्मणबालकानां किमपि किमुच्यते अस्मत् धर्मोपदेशशिबिरम् आयोजितम्. अस्मत् हिन्दूधर्मस्य परिचयः बालकेभ्यः कार्यः इति, बालकेभ्यः हिन्दूधर्म उपदेष्टव्यः इति. विविधसन्यासिनः पण्डितांश्च आनीय विविधसन्यासिनश्च आनीय आहूय उपदेशं कारितं तैः. अहमपि आहूतः. तत्र बालानां मनस्तरः, बालानां मनसि कीदृशः विचारो अस्ति यदि किञ्चित् विज्ञायते चेत् तेषाम् आनुगुण्येन उपदेष्टुं शक्यते. बालकानां न किञ्चित् अस्ति तत्र. अतः मयोक्तं को विषयः वक्तव्यः इति पृष्टे सति ते किं वदन्ति, भवानेव निश्चित्य किमपि वदतु, बालकेभ्यः यत् उपयोगी मन्यते तम् उपदिशतु, यत् भवानेव उपयोगी मन्यते तम् उपदिशतु इति. तमुपदिश इत्युक्ते वेदान्तो अस्ति, वयं तु वेदान्तिनः. एतत् वेदान्तः सर्वमपि उपदेष्टव्यः किं, कथमुपदेष्टव्यम् इति मम बालानां ते बालाः न किञ्चित् जानन्ति आदौ. द्वितीयविषयश्च आधुनिकबालाः सर्वेपि पाश्चात्यबुद्धिना किमुच्यते अनुप्राणिताः. पाश्चात्यबुद्धिरेव तेषां मनसि आहितमस्ति. आहितमित्युक्ते तत् प्रविष्टमस्ति. पाश्चात्यबुद्धि आहितमेव तेषां बुद्धिः, पाश्चात्यसंस्कारमेनैव आहिता बुद्धिः. अत एव ते किं वक्तव्यं, मयोक्तं किमपि प्रश्नं कुरु, तत् प्रश्नमेव विषयं कृत्वा अहं वक्ष्यामि इति. किमपि प्रश्नं कुरु, ते सामान्यलौकिकप्रश्नान् कुर्वन्ति. ते एक्साक्ट्लि विदेशी मतवत् प्रश्नं कुर्वन्ति. हू इस् द फौण्डर् आफ् हिन्दुइसम्? देन् तत् प्रश्नानुगुण्येनैव हिन्दूमतस्य फौण्डर् नास्ति इत्येव वक्तव्यं. फौण्डर् इति संस्थापकस्य प्रश्नः एव न उदेति इति न वदन्ति. सि तथा मतस्य न कश्चन फौण्डर् भवति. सि आध्यात्मिकमतस्य धर्मस्य संस्थापको न भवति. पुनरुद्धारकः भवति. धर्मस्तु अनादिः, यदा सृष्टिरस्ति तदा धर्मः अस्ति. तस्य संस्थापको न भवति, तस्य पुनरुद्धारकः एव भवति काले काले. धर्मसंस्थापनम् इत्युक्ते अस्मत् शास्त्रे भगवान् कृष्णः अवतरति धर्मसंस्थापनाय. संस्थापनम् इत्युक्ते पुनरुद्धारः, तावदेव. किन्तु प्रथमतया तस्य अवस्थापनं तथा नास्ति. किन्तु तेषां प्रश्नानुगुण्येनैव प्रतिवचनं देयं. प्रश्नः एव न निराकर्तव्यः. प्रश्नः एव निराक्रियते चेत् ते किमुच्यते विमूढाः भवन्ति. बुद्धिर्विमूढा भवति. किं वक्तव्यमिति दिङ्मूढाः भवन्ति. ಅಂದರೆ ದ ಮೈಂಡ್ ಬಿಕಮ್ಸ್ ಕನ್ಫ್ಯೂಸ್ಡ್, ದೇ ಡೋಂಟ್ ನೋ ಕಿಂ ವಕ್ತವ್ಯಂ. ಅತ ಏವ ಪ್ರಶ್ನಾನುಗುಣ್ಯೇನೈವ ಪ್ರತಿವಚನಂ ದೇಯಂ. ಪ್ರಶ್ನ ಏವ ಒಂದು ಫಾರ್ಮೆಟ್ ತಯಾರು ಮಾಡ್ತದೆ, ಒಂದು ಕಶ್ಚನ ಪ್ರಕಾರಂ ನಿರ್ಮಾತಿ, ಪ್ರಾರೂಪಂ ನಿರ್ಮಾತಿ. ಅಂದರೆ ಹಿಂದೂ ಧರ್ಮಂ ತತ್ ಪ್ರಕಾರೇಣೈವ ತೇನೈವ ಪ್ರಕಾರೇಣ ಹಿಂದೂ ಮತಸ್ಯ ವರ್ಣನಂ, ಹಿಂದೂ ಮತಸ್ಯ ಪ್ರತಿಪಾದನಂ ತೇನ ಪ್ರಕಾರೇಣೈವ ಕರ್ತವ್ಯಂ. ದಟ್ ಪ್ರಕಾರ ಕಂಡೀಷನ್ ಕರೋತಿ, ಪ್ರಕಾರೇಣ ಕೇನಚಿತ್ ಪ್ರಕಾರೇಣ ಕಂಡೀಷನ್ ಕುರುವಂತಿ. ಅಂದರೆ ಒಂದು ಮೌಲ್ಡ್ ತಯಾರು ಕುರುವಂತಿ. ತದಾನುಗುಣ್ಯೇನೈವ ಹಿಂದೂ ಮತಮಪಿ ವರ್ಣಯಿತವ್ಯಂ. ಫಸ್ಟ್ ಅದನ್ನೇ ಡಿಸ್ಮಿಸ್ ಮಾಡಿ ಹಿಂದೂ ಧರ್ಮಾನುಗುಣ್ಯೇನ ಧರ್ಮ ನ ಕಶ್ಚಿತ್ ಸ್ಥಾಪಯತಿ ಯಥಾ ಜಗತಿ ಕಿಮುಚ್ಯತೆ सूर्यचन्द्रादयः प्रथमे वसन्ति. सूर्यः केन स्थापितः इति कश्चन पृच्छति किम्? सूर्यः केन स्थापितः इति
न कश्चन मनुष्यः प्रवादी वा स्थापयति, सूर्यः सृष्टिकालात् आदितः एव अस्ति। एवं किल? सृष्टिर्नाम एते सर्वेपि पदार्थाः अन्तर्गच्छन्त्येव, अन्तर्भवन्त्येव। अत एव तथा आदितः किम्? आदिर्नाम नास्ति, आदिरित्येव जगदन्तर्गतः। आदिरिति कालान्तर्गतविषयः, काल एव जगदन्तर्गतः। अत एव काले कदाचित् आयाति, काले कदाचित् प्रारभते इति मनुष्यबुद्धिः। मनुष्यः काले जनित्वा काले कदाचित् गृहं निर्माति, काले तस्य गृहं निर्माति, काले पुस्तकं पठति। अत एव प्रष्टुं शक्यते कदा इदं पुस्तकं पठितुम् आरब्धं त्वया, कदा तव गृहं निर्मितम् इति प्रष्टुं शक्यते अल्लवे? तथा कदा एतत् आरब्धम् इत्युक्ते जगत् कथम् आरब्धम् इत्युक्ते जगत् कदाचित् काले आरब्धं किम्? काल एव जगदन्तर्गतः। जगतः आरम्भः कदाचित् कस्मिंश्चित् काले कस्मिंश्चित् दिनाङ्कविशेषे कस्मिंश्चित् विशेषदिनाङ्के जगदारब्धं किम्? काल एव जगदन्तर्गतः। अत एव जगतः आदित्वं न ऊहितुं शक्यते। अयं हिन्दूधर्मः। अत एव यथा कश्चन तस्य प्रवादी कः, तस्य ग्रन्थः कः, तस्य ईश्वरः कथं वर्तते, कथं जगदसृजत्, किमर्थं जगत् सृजति। यथा बैबल् ग्रन्थेषु, बैबल् आदिग्रन्थेषु अस्ति, ईश्वरः एतत् प्रयोजनाय जगत् सृजति, तस्य स्वर्गं नरकं च भवति। मनुष्यस्य जीवनलक्ष्यं किं? मरणोत्तरं कुत्र गच्छति, किं करोति? मरणोत्तरं किं गच्छति? मरणोत्तरं एकमेव लक्ष्यं, स्वर्गं वा नरकं वा। अस्माकं तथा नास्ति। जीवनस्तु प्रवाहवदेव, अनादि अनन्तः प्रवाहः। तत्र स्वर्गनरकादयः मध्ये आगच्छन्ति। जीवनमध्ये स्वर्गनरकादयः कर्मफलमिति कार्यकारणभावेन अन्तर्भवन्ति। स्वर्गनरकादयः कार्यकारणभावे अन्तर्भवन्ति। अस्माकं तु जगदेव कार्यकारणरूपः अनादि अनन्तः चक्रवत् परिवर्तते। मनुष्याः जायन्ते, कर्माणि आचरन्ति, फलानि अनुभवन्ति, कदाचित् विशेषपुण्यं कुर्वन्ति, मरणानन्तरं स्वर्गं गच्छन्ति, कञ्चित् कालं तित्वा पुनरायान्ति। एवं चक्रवत् परिवर्तते। एवं वक्तव्यम् अस्मात् उपदेशे। अस्मत् हिन्दूधर्मः एवम् उपदेष्टव्यः। किन्तु एतद् विहाय इस्लां क्रिस्तु मतस्य किञ्चित् माडल् अस्ति। माडल् इत्युक्ते तस्य प्रारूपः, प्रारूपः अस्ति। तत् प्रारूपानुगुण्येनैव हिन्दुमतस्य वर्णनमपि तथैव कार्यम् इति कुर्वन्ति। तेन किं भवति? हिन्दुमतस्वरूपं नावगम्यते। इस्लां माडल्, क्रिस्टियन् माडल् आनुगुण्येन यदि हिन्दूधर्मः वर्ण्यते चेत् हिन्दूधर्मस्य निजस्वरूपं नावगम्यते। केवलम् इस्लां मत क्रिस्तुमत इस्लां मतस्य तुलनया तत् अन्ते क्रिस्तुमतात् केन अंशेन भिन्नः, केन अंशेन समानः इत्येव ज्ञायते। कश्चित् अल्पांशेन भिन्नो अस्ति, किन्तु मेन् माडल् क्रिस्टियानिटी एव भवति, क्रिस्तुमतमेव भवति। तेन हिन्दूधर्मः नावगन्तुं शक्यते अल्लवे? अस्मत् शास्त्रेषु कुत्रचिदपि कः प्रवादी, ईश्वरः किं सृजत्, प्रवादी कः, एकैकग्रन्थः कः, मरणोत्तरं कुत्र गच्छति, शाश्वतस्वर्गम् इत्यादिकं नोपदिश्यते। कार्यकारणभावः। एकदैव जगतु शाश्वतस्वर्गं भवति, शाश्वतनरकं वा भवति। ओके, जगत् कञ्चित् कालं तिष्ठति। यथा ईश्वरः तेषाम् अनुगुण्येन यथा ईश्वरः जगदसृजतु, तदैव कदाचित् जगत् प्रलयं करोति। यदा प्रलयानन्तरं किं भवति? सर्वेपि स्वर्गं वा नरकं वा गच्छन्ति। तदनन्तरं किम्? अनन्तरं न किमपि अस्ति, जगन्न भवत्येव इति ऊहितुं शक्यते किं तथा? अनादि अनन्तस्य जगतः स्वप्नस्य, अनादि अनन्तस्य जगतः अनादि अनन्तत्वमेव तिष्ठति। ಆದ್ದರಿಂದ तथैव भर्तृप्रपञ्चः किमपि माडल् कृतवान्।
ಭರ್ತೃಪ್ರಪಂಚಸ್ಯ ಮಾಡೆಲ್ ಗೃಹೀತ್ವ ಭಾಷ್ಯಕಾರಃ ವ್ಯಾಖ್ಯಾತುಮ್ ಆರಬ್ಧ. ಅತಏವ ಅದೇ ಇದು ಏನು ಹೊಂದುತ್ತಾ ಇಲ್ಲ ಮಂತ್ರಕ್ಕೆ. ಮಂತ್ರಾತ್ ವಿಷಯಾಂತರಂಗತ್ವ అంటే ಪ್ರಸಂಗಾತ್ ಅಪ್ರಸಂಗ ವಿಷಯಾ ಅಪ್ರಾಸಂಗಿಕ ವಿಷಯಾನ್ ಆನೀಯ ತೇ ಕಿಮರ್ಥಮತ್ರ ವಿಚಾರ್ಯಂತೆ ಇತಿ ಅಸ್ಮಾಕಂ ಸಂದೇಹೋ ಜಾಯತೆ. ಕುತ ಇತಿ ಚೇತ್ ತತ್ ಭರ್ತೃಪ್ರಪಂಚಃ. ಭರ್ತೃಪ್ರಪಂಚಸ್ಯ ಮಾಡೆಲ್ ಗೃಹೀತ್ವ ತದನುಗುಣ್ಯೇನೈವ ವ್ಯಾಖ್ಯಾನಂ ಚ ಕಿಂಚಿತ್ ಯತ್ರ ಯತ್ರ ಅಸ್ಮಾಕಂ ಭೇದೋ ಅಸ್ತಿ ಭರ್ತೃಪ್ರಪಂಚಾತ್ ತಂ ಭೇದಸ್ಯ ನಿರೂಪಣಪೂರ್ವಕಂ ವ್ಯಾಖ್ಯಾನಂ ಕೃತಂ. ಹಿಂದೂ ಮತವನ್ನು ಕ್ರಿಸ್ಟಿಯಾನಿಟಿ ಮಾಡೆಲ್ಗೆ ಅನುಗುಣವಾಗಿ ಎಕ್ಸ್ಪ್ಲೇನ್ ಮಾಡಿದ್ದರೆ ಹೇಗಿರುತ್ತದೆ? ಈಗಿನ ಹಿಂದೂಗಳೆಲ್ಲ ಅದೇ. ಏಕೆಂದರೆ ನಮ್ಮ ವಿವೇಕಾನಂದ ಗಾಂಧೀಜಿ ಎಲ್ಲ ಹಾಗೆ ತುಂಬಿಬಿಟ್ಟರು ಅಲ್ಲವೇ? ಅವರೆಲ್ಲರೂ ಟ್ರೈನ್ ಟು ಕಂಪೇರ್ ವಿತ್ ಅದರ್ ರಿಲಿಜನ್ಸ್. ಅನ್ಯಮತೈ ತುಲನಾಂ ಕರ್ತುಂ ಪ್ರಯತಿತೈ ಗಾಂಧಿ ವಿವೇಕಾನಂದಾದಿಭಿಃ ಸರ್ವೈರಪಿ ಹಿಂದೂಧರ್ಮ ತಥೈವ ವರ್ಣಿತಃ. ಅತಏವ ಅಧುನಾತನಾಃ ಅಸ್ಮತ್ ಜನಾಃ ತಥೈವ ಅವಗಚ್ಚಂತಿ. ತತ್ಸರ್ವಂ ಮಾಡೆಲ್ ಪರಿತ್ಯಜ್ಯ ಪ್ರಾರೂಪಂ ಪರಿತ್ಯಜ್ಯ ಹಿಂದೂಧರ್ಮಸ್ಯ ಉಪದೇಶಃ ಬಾಲಾನಾಂ ಕೃತೆ ಪೂರ್ವಕಾಲೇ ಕಥಮಾಸೀತ್. अस्माकं बाल्यकाले हिन्दूधर्मस्य उपदेशः अन्यथैव आसीत्, यथा शास्त्रेषु आसीत्. पुनरपि जननं पुनरपि मरणम् अनादि अनन्तः जगत् सृष्टि प्रलयः इत्येव उक्तम् अस्माकं. कार्यकारणप्रवाहः निरन्तरप्रवाहः अनादि अनन्तप्रवाहः चक्रवत् परिवर्तन्ते. अस्माकं चक्रवदेव एवमेव अवगतम् अस्माभिः. अनन्तरकाले दृष्टे सति इति क्रिस्तुमतन्तु एवमुच्यते किमुच्यते तत् विचित्रवत् अभात्, अस्माकम् आश्चर्यवद् अभात्, अयुक्तम् आश्चर्यवच्च अभात् अस्माकं. किन्तु येषु दिनेषु सर्वेपि हिन्दुमतमपि तथैव पश्यन्ति. आल् आर् वन्, देर् वास् नो कास्ट सिस्टम्. गाड् क्रियेटेड् आल् ಈಕ್ವಲ್ಸ್. Only man created all these things. So, ekandre idols are man-made. All this nonsense we never had. Because I am purely Hindu. I was born and brought up in a Hindu way alone. Ee Western buddhi I never had. But yadyapi English medium na patanti chedapi sai bhavaha agataha sarvatra pracharangataha. येषु दिनेषु तत्रैव दृश्यते. अत एव भर्तृप्रपंच माडल् गृहीत्वा एवं व्याख्यानम् आरब्धम्. नो चेत् एतत् सर्वम् अबिभेत् नैवरेमे एतत् सर्वं केवलं सृष्ट्यर्थमुच्यते. तत् प्रजापतेः स्वरूपं नोच्यते. अत्र प्रजापतिः भीतवान्, अनन्तरं प्रजापतिः सुखं नान्वभूत्, सुखार्थं सृष्टिं करोति इति एतत् अत्र तात्पर्यं नास्ति. प्रजापतेः विश्वरूपता अत्र उपदेष्टव्या तावदेव. प्रजापतेः विश्वरूपत्व यथा तैत्तरीयमन्त्रे सृष्टि किमर्था इत्युक्ते परमात्मनः अनन्तत्वप्रतिपादनाय सृष्टिरुक्ता. तत्र भाष्यमस्ति चेत् पश्य अनन्तरं तत् तस्माद्वा एतस्मादिति अस्य वाक्यस्य प्रारम्भे उपोद्घातत्वेनैव संबंधोक्तौ भाष्यकारैः किमुक्तं पश्य. अनन्तत्वप्रतिपादनायैव स उक्तः. अत्रापि विराट् पुरुषस्य विश्वरूपत्वप्रतिपादनायैव इयं सृष्टिः. विराट् पुरुषस्य विश्वरूपत्वप्रतिपादनायैव सृष्टिः तावदेव. अल्लवे? लौकिक कारणं किं? लौकिक इत्युक्ते सामान्यमनुष्यः कुत्रचित् भोजनं कृत्वा उपविशति. भोजनं तु द्वितीय उदाहरणं भवति. प्रथम उदाहरणम् अन्यत् किमपि वदामि. कश्चन किमुच्यते, धनं नास्ति, वित्तं नास्ति, ब्रह्मचारी तस्य उद्योगो नास्ति, किमपि पत्नी नास्ति, कञ्चित् कालं जीवति, बालवति, तत् परिभ्रमति.
अनन्तरकाले अहो मम उद्योगं नास्ति, सम्पादनं धनं नास्ति, मम पत्नी अपि नास्ति, मम पत्नी चेत् मम पुत्राः चेत् अहं तैः सह सुखेन जीवामि इति मन्यते। तदा सुखार्थं कश्चित् करोति, उद्योगं सम्पादयति, पुनर्विवाहमपि करोति, तैः सह सुखेन जीवति। एतत् सामान्यमनुष्यः एवं करोति, लौकिकः, सामान्यमनुष्यः इति लौकिकः। तत् गृहीत्वा अत्र उदाहरणं कथार्थमेव। अत एव सैव नैव रेमे, स ब्रह्मचारी आसीत्, नैव रेमे, अत एव मम पत्नी अपेक्षिता इति पत्नीं प्राप्नोति। एतत् लौकिक माडल्, लौकिकप्रारूपं गृहीत्वा अत्र उपदिश्यते। किन्तु लौकिक उदाहरणं, लौकिकमत्र केवलम् उदाहरणं क्रियते। प्रजापतिः वस्तुतः एव तथा अस्ति, सुखरहितः अस्ति, सुखम् अपेक्षते इति न मन्तव्यं। तत् वस्तुतः एव प्रजापतौ न योजयितव्यं। सुखराहित्यं, दुःखानुभवः प्रजापतौ वस्तुतः एव आसीत् इति न चिन्तितव्यं। यथा लौकिकः सृष्टिं यथा करोति, सृष्ट्यर्थमेव लौकिकवत् कल्पना। अथवा द्वितीयम्, अस्मत् अखण्डानन्दस्वामिभिरुच्यते, पुराणेषु अपि एवं वर्णितमस्ति। कदाचित् सुखेच्छुः लौकिकः एवं करोति। कदाचित् सुखी अपि भवति मनुष्यः, उद्योगमस्ति, तस्य वृत्तिरस्ति, उद्योगमित्युक्ते वृत्तिका न जीविका अस्ति, धनमस्ति, गृहमस्ति, पत्न्यादयः सन्ति, पुत्रादयः सन्ति, क्षेत्रमस्ति, सेवकाः सन्ति, सर्वमप्यस्ति। भोजनं जातं, भोजनं कृत्वा कश्चित् उत्तम आसने, सुखासने उपविष्टः। उपविश्य किं करोति? सर्वमपि सुखमेव अस्ति, एवं किल? अत एव तस्य चिन्ता जाता, अत्रैव उपविश्य आनन्दम् अनुभवामि, तथापि किञ्चित् लीलार्थं बहिर्गत्वा पश्यामि अल्लवे। ಒಂದು कामार्थं एकविध क्रिया भवति। अयं तु प्रथमप्रकारः। द्वितीयप्रकारः न तु सुखार्थं क्रिया भवति, सुखेन क्रिया भवति। भेदः अवगतः। सुखार्थं क्रिया, सुखार्थं कर्मकरणम् एकः प्रयत्नः। कदाचित् सुखार्थं न करोति, सुखी सन् कर्म करोति। हलो, सुखी सन् कर्म करोति। अस्य अन्यद् उदाहरणं ददामि। अयं तु विद्यावान् धनिकः, अत्यन्तसम्पन्नः राजा, तस्य सम्पदस्ति, सम्पत्तिरस्ति, पत्नी अस्ति, पुत्राः सन्ति, गृहमस्ति, सुखेन भोजनमपि कृतवान्, अधुना सुखेन उपविष्टः। किं करोति? केवलं क्रीडार्थं, लीलार्थं कुत्रचित् अन्यत्र गच्छामि, पिक्निक् वत्, किमपि एण्टर्टैन्मेण्ट् वत्, मनोरञ्जनाय कुत्रचित् गन्तुमिच्छति, एवं किल? मनोरञ्जनार्थं तत्र गन्तुमिच्छति, सुखी एव अस्ति, तथापि क्रीडार्थम् अन्यत्र गच्छति। क्रीडार्थम् एतत् कुरु जस्ट् फॉर टाइम पास, ಏನು ಹೇಳ್ತಾರೆ ಅದಕ್ಕೆ, ಕಾಲಕ್ಷೇಪಾರ್ಥಂ। ಕಾಲಕ್ಷೇಪ ಇತ್ಯುಕ್ತೆ ಸುಖಾರ್ಥಂ ಇತಿ ನ, ಸುಖಾರ್ಥಂ ಇತ್ಯುಕ್ತೆ किमपि इच्छया करोति, कालक्षेपः इत्युक्ते इच्छया न करोति, सुखी एव अस्ति, तथापि केवलं लीलामात्रं क्रीडार्थम्। एतत् द्विविध उदाहरणानि सन्ति। अत्र उदाहरणं गृहीतं, कदाचित् द्वितीय उदाहरणमपि दातुं शक्यते। द्वितीय उदाहरणं सम्यक् युज्यते। अत्र नैव रेमे इत्युक्ते यद्यपि सुखी तथापि लीलारूपम् इच्छति इति अवगन्तव्यम्। नैव रेमे इत्युक्ते दुःखी आसीत्, सुखार्थं द्वितीयम् ऐच्छति इत्युक्ते प्रथम उदाहरणं भवति, अत्यन्तलौकिकानाम् उदाहरणं भवति। किञ्चित् प्रौढानां राजसदृशानां किमुच्यते, धनिकानां राजसदृश पुरुषाणाम् उदाहरणं दीयते चेत् तदा किं भवति? तस्यानुगुण्येन एवं वक्तव्यं, सर्वमपि अस्ति, सम्पदस्ति, भोगमस्ति, भोगः अस्ति, सर्वमपि अस्ति, सुखी एव अस्ति, किञ्चित् लीला कर्तुम् इच्छया एवम् आकर्षित्,
ನೈವರೇಮೆ ಅಂದರೆ ಏನು? ಹಿ ಫೆಲ್ಟ್ ಬೋರ್ಡ್ ಎಂದು ಹೇಳಬೇಕು. ಸವೈ ನೈವರೇಮೆ ಅಂದರೆ ಹಿ ಫೆಲ್ಟ್ ಬೋರ್ಡ್ ಅಂದರೆ ಏನು? ಹಿ ವಾಂಟೆಡ್ ಲಿಟಲ್ ಎಂಟರ್ಟೈನ್ಮೆಂಟ್, ದಟ್ಸ್ ವೈ ಹಿ ವೆಂಟ್ ಫಾರ್ ಎಂಟರ್ಟೈನ್ಮೆಂಟ್ ಅಷ್ಟೇ. ನಾಟ್ ದಟ್ ಹಿ ಈಸ್ ಅನ್ಹ್ಯಾಪಿ, ನಿಜವಾಗಿ ಏನೋ ಕೊರತೆ ಇತ್ತು, ದುಃಖವಿತ್ತು, ಸಂಸಾರ ದುಃಖ ಅನುಭವಿಸ್ತಾ ಇದ್ದಾನೆ, ನನಗೆ ಪತ್ನಿ ಇಲ್ಲ, ಪತ್ನಿ ಬೇಕು, ಅದಲ್ಲ. ಹಿ ವಾಂಟೆಡ್ ಜಸ್ಟ್ ಅನ್ ಎಂಟರ್ಟೈನ್ಮೆಂಟ್. ಬಿಕಾಸ್ ಎವ್ರಿಥಿಂಗ್ ಇದೆ, ಏನು ಮಾಡಬೇಕು, ಜಸ್ಟ್ ಫಾರ್ ಟೈಮ್ ಪಾಸ್ ಅಲ್ಲಿ ಹೋಗೋಣ. ತಥಾಪಿ ವರ್ಣಯಿತು ಶಕ್ಯತೆ. ಅದು ಹಾಗೆ ಮಾಡಲಿಲ್ಲ. ಏಕೆ ಅಂದರೆ ನನಗನ್ನಿಸುತ್ತದೆ ಆ ಭರ್ತು ಪ್ರಪಂಚ ಪುಸ್ತಕ ಸಿಕ್ಕಿದ್ದರೆ ಇದೆಲ್ಲ ಆಗುತ್ತಿತ್ತಪ್ಪ. ಭರ್ತು ಪ್ರಪಂಚ ಪುಸ್ತಕ ನಾಶ ಮಾಡಿಬಿಟ್ಟರು ಯಾರು? ಈ ಮುಸ್ಲಿಂ ಜನರೇ. ಈ ಇನ್ವೇಡರ್ಸು ಒಲ್ಲ ನಮ್ಮ ಲೈಬ್ರರೀಸ್ ಡಿಸ್ಟ್ರಾಯ್ ಮಾಡಿದ್ದಾರೆ. ನಲಂದ ಅದೆಲ್ಲ ಪಾಕಿಸ್ತಾನಲ್ಲಿ, ಇನ್ನು ಎಲ್ಲ ಕಡೆ. ಇಲ್ಲದಿದ್ದರೆ ಭರ್ತು ಪ್ರಪಂಚ ಪುಸ್ತಕಂ ಕುತ್ರಚಿತ್ ಕಾಶ್ಮೀರ್, ಪಾಕಿಸ್ತಾನ್, ಕಾಶ್ಮೀರ್, ನಲಂದ, ಆಲ್ ದ 3 ಆರ್ ಡಿಸ್ಟ್ರಾಯ್ಡ್. ಪಾಕಿಸ್ತಾನ್ ದೇಶे लाहोर इत्यादिषु उत्तम ग्रन्थालयाः आसन्, तत्र एतानि सर्वाणि व्याख्यानानि आसन्, बहवो ग्रन्थाः सर्वेपि नष्टाः. ಅದು ಸಿಕ್ಕಿದ್ದರೆ ಅದು ಭರ್ತು ಪ್ರಪಂಚ ವ್ಯಾಖ್ಯಾನಂ ಭವೇದಿತಿ ಮಮ ಭಾತಿ. ತದಾನುಗುಣ್ಯೇನ ಕಿಂಚಿತ್ ಪರಿವರ್ತನಂ ಕೃತ್ವಾ ಭಾಷ್ಯಕಾರೈರೇವ ಮುಕ್ತಂ ಇತಿ ಭಾತಿ. ಅತಯೇವ ಭರ್ತು ಪ್ರಪಂಚಂ ವಿಸ್ಮೃತ್ಯ ಪಕ್ಕಕ್ಕಿಟ್ಟು ಕೇವಲ ಬೃಹದಾರಣ್ಯಕವು ಮಂತ್ರಂ ಗೃಹೀತ್ವ ಸಾಕ್ಷಾತ್ ವ್ಯಾಖ್ಯಾಯತೆ ಚೇತ್ ಕಿಂಚಿತ್ ಅನ್ಯತಾ ರೂಪಮಾಯಾತಿ. ಯದ್ಯಪಿ ಸಿದ್ಧಾಂತಸ್ತು ಅದ್ವೈತ ಏವ, ತತ್ರ ದೋಷೋ ನಾಸ್ತಿ, ತತ್ರ ಭೇದೋ ನಾಸ್ತಿ, ಅದ್ವೈತ ಸಿದ್ಧಾಂತಃ ಏವ ಭಾತಿ, ಕಿಂತು ಕಿಂಚಿತ್ ಸ್ಪಷ್ಟತೆಯ ಮಂತ್ರಾನಾಮ ಅನುಗುಣ್ಯೇನ ಭವತಿ. ಅದು ಭರ್ತು ಪ್ರಪಂಚ ಹೀಗೆ ಮಾಡಿ ವಿಷಯಾಂತರಕ್ಕೆ ಎಳೆದು ಶಂಕರರು ಅದನ್ನೇ ಕರೆಕ್ಟ್ ಮಾಡಿ ಆ ಮಾಡಲ್ ಇಟ್ಕೊಂಡರು. ಅದಕ್ಕೋಸ್ಕರ ಹೀಗೆ ಆಯಿತು ಎಂದು ನನ್ನ ಅಭಿಪ್ರಾಯ. ಇದು ಹೊಂದುತ್ತದಾ ಅಲ್ಲವಾ ನೀವು ಯೋಚನೆ ಮಾಡು. ಸುಮ್ಮನೆ ಇದು ನನ್ನ ಕಲ್ಪನಾ ಇತ್ಯುಕ್ತೆ ಎವಂ ಭಾತಿ ಇತಿ. ಅಸ್ತು ಸಮಯೋ ಜಾತಃ. ಸವೈ ನೈವರೇಮೆ ತಸ್ಮಾದೇಕಾಕಿ ನವರ್. ಅಸ್ತು ಭಾಷ್ಯಕಾರಸ್ಯ ವ್ಯಾಖ್ಯಾನಂ ಪಶ್ಯಾಮಃ. ಕಿಂತು ಸುರೇಶ್ವರೇಣ ಉಕ್ತಂ ತದಪಿ ಶ್ವೋ ಏವ ವಕ್ಷ್ಯಾಮಿ. ಸುರೇಶ್ವರರು ಹೇಳಿದ್ದಾರಲ್ಲ ಅದಕ್ಕೆ, ಇದು ವಿರಾಟ ಐಕ್ಯವೇ ಹೊರತು ಬ್ರಹ್ಮೈಕ್ಯವಲ್ಲ ಎಂದು ಹಿಂದೆ ಹೇಳಿದ್ದೀನಲ್ಲ ನಿನ್ನೆ. ಹಲೋ, ಏಕೆಂದರೆ ನೀನು ಮಾತು ಕೇಳಿಸ್ತಾ ಇಲ್ಲ. ಅಂದರೆ ವಿರಾಡೈಕ್ಯ ಜ್ಞಾನವೇ, ಏಕೆಂದರೆ ಮುಂದಿನ ಮಂತ್ರಕ್ಕೆ ಹೊಂದಲ್ಲ ಎಂದು ಹಾಗೆ ಹೇಳಿ ಏನು ಮಾಡಿದ್ದಾರೆ. ಅದೆಲ್ಲ ತತ್ಸರ್ವಂ ಶೋ ವಕ್ಷಾಮಿ ಸಮಯೋಜಾತಃ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ ತತ್ಸತ್.